श्री पुष्पदंत विरचितं शिवमहिम्न स्तोत्रम्। ओं नमः शिवाय। महिम्नः पारं ते परमविदुषः यदि असदृशी स्तुतिः ब्रह्मादीनामपि तद् अवसन्नाः त्वयि गिरः। अथ अवाच्यः सर्वः स्वमतिपरिणाम अवधिगृह्णन् ममापि एष स्तोत्रे हर निरपवादः परिकरः। अतीतपन्थानं तव च महिमा वाङ्मनसयोः अतद्व्यावृत्या यं चकितम् अभिदत्ते श्रुतिरपि स कस्य स्तोतव्यः कतिविधगुणः कस्य विषयः। पदे तु अर्वाचीने पतति न मनः कस्य न वचः। मधुस्फीता वाचः परमम् अमृतं निर्मितवतः तव ब्रह्मन् किं वागपि सुरगुरोः विस्मयपदं मम तु एतां वार्णी गुणकथनपुण्येन भवतः पुनामि इति अर्थे अस्मिन् पुरमथन बुद्धिः व्यवसिता। तव ऐश्वर्यं यत्तत् जगत् उदय रक्षा प्रलयकृत् त्रयी वस्तु व्यस्तं त्रिसृषु गुणभिन्नासु तनुषु अभव्यानाम् अस्मिन् वरद रमणीय अमरमणिं विहन्तुं व्याक्रोशीं विदधत इह एके जडधियः। किम् ईहः किं कायः स खलु किम् उपायः त्रिभुवनं किम् आधारः दाता सृजति किम् उपादान इति च। अतर्क्य ऐश्वर्ये त्वयि अनवसर दुस्तः हतधियः कुतर्को अयं कांश्चित् मुकरयति मोहाय जगतः। अजन्मानः लोकाः किम् अवयवन्तः अपि जगताम् अधिष्ठातारं किं भवविधिः अनादृत्य भवति। अनीशः वा कुर्यात् भुवनजनने कः परिकरः यतो मन्दाः त्वां प्रति अमरवर संशेरत इमे। त्रयी सांख्यं योगः पशुपतिमतं वैष्णवम् इति प्रभिन्ने प्रस्थाने परमिदम् अधः पथ्यमिति च। रुचीनां वैचित्र्यात् ऋजुकुटिल नानापथजुषां नृणाम् एकः गम्यः त्वम् असि पयसाम् अर्णव इव। महा उक्षः कट्वाङ्गं परशुः अजिनं भस्म फणिनः कपालं च इति यत्तव वरद तन्त्र उपकरणं सुराः तां रुद्धिं ददति तु भवत् भूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति। ध्रुवं कश्चित् सर्वं सकलम् अपरः तु अध्रुवमिदं परः द्रव्य अद्रव्ये जगति गदति व्यस्तविषये समस्ते अपि एतस्मिन् पुरमथन तैः विस्मित इव स्तुवन् जिह्वेमि त्वां न खलु ननु दृष्टा मुखरथाम्। तव ऐश्वर्यं यत्नात् यद् उपरि विरिञ्चिः हरिः अधः परिच्छेतुं यातौ अनिलम् अनलस्कन्दवपुषः ततो भक्तिश्रद्धा भरगुरुगुणभ्यां गिरिश यत् स्वयं तस्ते ताभ्यां तव किम् अनुवृत्तिः न फलति। अयत्नात् आसाद्य त्रिभुवनम् अवैरव्यतिकरं दशास्यः यद्बाहून् अभृत रणकण्डूपरवशान् शिरपद्मश्रेणी रचित चरण अम्बोरुह बलेः स्थिरायाः त्वद्भक्तेः त्रिपुरहर विस्फूर्जितम् इदम्। अमुष्य त्वत्सेवा सम् अधिगतसारं भुजवनं बलात् कैलासे अपि त्वद् अधिवसतौ विक्रमयतः अलभ्य आपाताले अपि अलसचलित अंगुष्ठशिरसि प्रतिष्ठा त्वयि आसीद् ध्रुवम् उपचितः मुह्यति कलः यद्रुद्धिं सुत्राम्नः वरद परम उच्चैः अपि सति अधश्चक्रे बाणः परिजनविधेय त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरि त्वच्चरणयोः न कस्यापि उन्नत्यै भवति शिरसः त्वयि अवनतिः। अखण्ड ब्रह्मांड क्षय चकित
देवासुरकृपा विधेयस्य आसीत् यः त्रिनयन विषं संहृतवतः स कल्माषः कण्ठे तव न कुरुते न श्रियम् अहो विकारो अपि श्लाघ्यः भुवनभयभङ्गव्यसनिनः असिद्धार्थाः नैव क्वचिदपि स देव असुरनरे निवर्तन्ते नित्यं जगति जयिनः यस्य विशिकाः स पश्यन् ईश त्वाम् इतरसुरसाधारणम् अभूत् स्मरः स्मर्तव्य आत्मा न हि वशिषु पत्यः परिभवः महीपाद आघातात् व्रजति सहसा संशयपदं पदं विष्णोः भ्राम्यद्भुजपरिगरुग्णग्रहगणं मुहुः द्यौः दौस्त्यं याति अनिभृतजटा ताडित तथा जगद्रक्षायै त्वं नटसि ननु वामयेव विभुतां वियद्व्यापी तारागणगुणितफेन उद्गमरुचिः प्रवाहो वारां यः पृषत लघुदृष्टः शिरसि ते जगद्द्वीपाकरं जलधिवलयं तेन कृतमिति अनेन एव उन्नेयं धृतमहिम दिव्यं तव वपुः रथक्षोणी यन्ता शतधृतिः अगेन्द्रः धनुः अथ रथाङ्गे चन्द्रार्कौ रथचरणपाणिः शरयति दिदक्षोः ते को अयं त्रिपुरतृणम् आडम्बरविधिः विधेयैः क्रीडन्त्यः न खलु परतन्त्राः प्रबुधियः हरिः ते साहस्रं कमलबलिम् आधाय पदयोः यदा एक ऊने तस्मिन् निजम् उदहरत् नेत्रकमलं गतः भक्ति उद्रेकः परिणतिम् असौ चक्रवपुषः त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगताम् क्रतौ सुप्ते जगत्त्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वस्तं फलति पुरुष आराधनं मृते अतः त्वां सम्प्रेक्ष्य क्रतुषु फलदान प्रतिभुवं श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरः कर्मसु जनः क्रियादक्षः दक्षः क्रतुपतिः अधीशः तनुभृतां ऋषीणां ऋत्विज्यं शरणद सदस्याः सुरगणाः क्रतुभ्रंशः त्वत्तः क्रतुफलविधानव्यसनिनः ध्रुवं कर्तुं श्रद्धा विदुरम् अभिचाराय हि मकाः प्रजानाथं नाथ प्रसवम् अभिखं स्वां दुहितरं गतं रोहिद्भूतां रमयिषुं ऋष्यस्य वपुषा धनुष्पाणेः यातं दिवमपि सपत्राकृतम् अमुं त्रसन्तं ते अद्यापि त्यजति न मृगव्याधरभसः स्वलावण्य आशंसा धृतधनुषम् अह्नाय तृणवत् पुरप्लिष्ठं दृष्ट्वा पुरमतन पुष्पायुधमपि यदि स्त्रैणं देवी यम् अनिरथ देह अर्धघटनात् अवैति त्वाम् अद्धा बथ वरद मुग्धा युवतयः श्मशानेषु आक्रीडा स्मरहर पिशाचाः सहचराः चिताभस्म आलेपः स्रगपि नृकरोटि परिकरः अमङ्गल्यं शीलं तव भवतु नाम एवम् अखिलं तथापि स्मर्तॄणां वरद परमं मङ्गलम् असि मनः प्रत्यक्चित्ते स विदाय आत्मरुतः प्रहृष्यत् रोमाणः प्रमदसलिल उत्सङ्गतिदृशः यद् आलोक्य आह्लादं ह्रद इव निमज्य अमृतमये ददति अन्तः तत्त्वं किमपि यमिनः तत्किल भवान् त्वम् अर्कः त्वं सोमः त्वमसि पवनः त्वं हुतवहः त्वम् आपः त्वं व्योम त्वम् धरणिः आत्मा त्वम् इति च परिचिन्नाम् एवं त्वयि परिणता बिभ्रति गिरं न विद्मः तत्तत्त्वं वयमिह तु यत्त्वं न भवसि
त्रयीं तिस्रः वृत्तिः त्रिभुवनम् अथो त्रीन् अपि सुरान् आकाराद्यै वर्णैः त्रिभिः अभिददत् तीर्णविकृति तुरीयं ते धाम ध्वनिभिः अवरुन्दानम् अणुभिः समस्तव्यस्तं त्वां शरणद गृह्णाति ओम् इति पदम् भवः शर्वः रुद्रः पशुपतिः अथ उग्रः सः महान् तथा भीम ईशानौ इति यद् अभिधान अष्टकम् इदम् अमुष्मिन् प्रत्येकं प्रविचरति देव श्रुतिरपि प्रियाय अस्मै दाम्ने प्रणिहित नमस्यो अस्मि भवते नमो नेदिष्टाय प्रियदेव दविष्टाय च नमः नमच्छोदिष्टाय स्मरहर महिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयन यभिष्टाय च नमः नमः सर्वस्मैते तद् इदम् अतिसर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्व उद्रिक्तौ मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणति चेतः क्लेशवश्यं क्व च इदं क्व च तव गुणसीमा उल्लङ्घिनी शश्वदृद्धिः इति चकितम् अमन्दीकृत्य मां भक्तिः आदात् वरद चरणयोः ते वाक्यपुष्प उपहारम् असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवर शाखालेखनी पत्रम् उर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानाम् ईश पारं न याति असुरसुरमुनीन्द्रैः अर्चितस्य इन्दुमौळेः ग्रथितगुणमहिम्नः निर्गुणस्य ईश्वरस्य सकलगणवरिष्ठः पुष्पदन्त अभिधानः रुचिरम् अलघुवृत्तैः स्तोत्रमेतच्चकार अहरहः अनवद्यं दुर्जटेः स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यः तथा अत्र प्रचुरतर धन आयुः पुत्रवान् कीर्तिमांश्च महेशात् न अपरः देवः महिम्नः न अपरा स्तुतिः अघोरात् न अपरः मन्त्रः नास्ति तत्त्वं गुरोः परं दीक्षा दानं तपः तीर्थं ज्ञानं यागादिकाः क्रियाः महिम्नः तव पाठस्य कलां न अर्हन्ति षोडशीं कुसुमदशननामा सर्वगन्धर्वराजः शशिधरवरमौळेः देवदेवस्य दासः सकलु निजमहिम्नः भ्रष्ट एव अस्य रोषात् स्तवनम् इदम् अकार्षीत् दिव्यं महिम्नः सुरगुरुम् अभिपूज्य स्वर्गमोक्ष एकहेतुं पठति यदि मनुष्यः प्राञ्जलिः न अन्यचेताः व्रजति शिवसमीपं किन्नरैः स्तूयमानः स्तवनमिदम् अमोघं पुष्पदन्तप्रणीतम् असमाप्तम् इदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहारी सर्वं ईश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमत्शङ्करपादयोः अर्पिता तेन देवेशः प्रीयता मे सदाशिवः तव तत्त्वं न जानामि कीदृशो असि महेश्वर यादृशो असि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालमेप्पटे नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कज निर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन प्रीणितः भवति भूतपतिः महेशः इति शिवमहिम्नस्तोत्रं समाप्तम्।